श्रीगणेशाय नमः प्रणम्य शिरसादेवं गौरीपुत्रं विनायकं भक्ता स्मरे नित्यं मायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च तु गजाननः द्वादशहितानि नामानि श्रीसन्ध्याय पटे नरः नचं विघ्नभयन्तस्यं सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्याधनार्ति लभते धनं पुत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्डिभिर्मासयफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभो ब्राह्मणेभ्य लिखित्वाय समर्पयेत, तस्य विद्या भवे सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनामनाशनः गणपतिस्तोत्रं सम्पूर्णम्